व्याख्या मुद्रां करसरसिजे पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीकैर्षण्णः अम्लानश्रीरमृतवृषदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्माय प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। पूर्वदिने तत्र विधिग्रहण प्रयोजन प्रसंगे तत्र तावत् बेभिदिता चेच्छिदिता माथितिकः अपि पचन् एतानि उदाहरणानि तत्र भाष्यकारेण प्रदर्शितानि। तेषु बेभिदिता चेच्छिदिता माथितिकः एतेषां व्याख्यानं जातमासीत्। अद्य अपि पचन् इति विषये चिन्तनं वर्तते। पच धातोः णिच् प्रत्यये कृते सति पाचयति इति रूपं भवति। यदा तस्मात् लुङ् लकारः क्रियते तर्हि पाच लुङ् इत्यवस्थायाम् अडागमे अपाचि ल तस्य स्थाने बहुत्वपेक्षायां तत्र प्रथम पुरुषैकवचने झि प्रत्ययः भवति। तस्य स्थाने अन्त आदेशे कृते सति अपाचि अन्त इति भवति। इतस्य इति सूत्रेण ति घटकस्य इकारस्य लोपे तकारस्य संयोगान्त लोपे अपाचि अन इत्यवस्था भवति। यतोहि अत्र तदनन्तरं तत्र च्लि प्रत्ययः भवति। च्लेः स्थाने अत्र णिजन्तत्वात् अत्र चङ् प्रत्ययः चङ् आदेशः भवति। तत्र स्थानिद्भावेन तत्र प्रत्ययत्वधर्मः आनीयते। अपाचि अन इत्यवस्था भवति। णेर् इत्यस्य णि इत्यस्य लोपे कृते सति णौचङ्गुब्धाय ह्रस्व इत्यनेन ह्रस्वे कृते सति अपच अन इत्यवस्थायां तत्र चङ् इत्यनेन द्वित्वे सनवद्भावे सनतः इति इत्वे दीर्घे च कृते सति अपि पचन् इति रूपं जायते। तो अपि पच अन इत्यवस्थायां तत्र अतोगणिते पररूपम् अपि भवति। तदा अपि पचन् इति रूपं सिद्ध्यति। अत्र यः एकादेशः पररूपरूपः तस्य यदा एकदेश विकृत मनन्यवत् तत्र अनि इत्यत्र अर्थात झि इत्यत्र झित्वम् अतिदिश्यते अर्थात तत्र झि प्रत्ययः स्वीक्रियते तर्हि अभ्यस्तात् परः भवति अनि इति अर्थात तत्र झि इति। तर्हि अत्र जुस् इत्यस्य आदेशः स्यात्। तो जुस् कृते सति अत्र अपि पचुः इति रूपं स्यात्। अपि पचन् इति रूपं न स्यात्। अतएव विधिग्रहणं क्रियते। विधिग्रहण क्रियमाणे अत्र परनिमित्तः विधिर्नास्ति। अस्माद्धेतोः अत्र स्थानिद्भावः न भवति। एवं रूपेण अत्र विचारः कृतः भाष्यकारेण। तत्र भाष्यग्रन्थः वर्तते अपि पचन् इति एकादेशे कृते
अभ्यस्ताज्झेर्जुस् भवति, जुस् भावः इति अभ्यस्ताज्झेर्जुस् इति भवति, अर्थात् जुस् भावः प्राप्नोति, स्थानितभावः न भवति, एवं रूपेण तत्र विचारः जायते। अत्र जुस् कथं स्यात् इति विषये एकदेशविकृतमन्यवत् इति न्यायेनैव अत्र अन् इत्यत्र झित् झि बुद्धिर्भवति, अनन्तरं तत्र आदिवत् भावेन एकदेशविकृतमन्य तत्र विधिवत् भवति, तो तस्य चङ्गः पररूपे कृते तस्य आदिवत् भावः तत्र जुस् प्राप्नोति अन्तादिवचति सूत्रेण। एवं विचारः तत्र विहितः। भाष्यकारः एतानि सर्वाणि प्रयोजनानि निराकृतानि। भाष्यकारः कथयति नैतानि सन्ति प्रयोजनानि। प्रातिपदिक निर्देशोऽयं, प्रातिपदिक निर्देशाः स्त्वर्थतन्त्राः भवन्ति, न काञ्चित् प्राधान्येन विभक्तिम् आश्रयन्ति, तत्र प्रातिपदिक कार्य निर्दिष्टे यां यां विभक्तिम् आश्रयितुं बुद्धि उपजायते सा सा आश्रयितव्या। अर्थात बेभिदिता चेष्टा मातिथिका एते ये प्रयोगाः अत्र प्रयोजनत्वेन दत्ताः सन्ति, ते प्रयोजनत्वेन विधिग्रहणस्य प्रयोजनानि एतानि न भवितुमर्हन्ति। बेभिदिता चेच्छेदिता मातिथिका एते सर्वेपि शब्दाः तत्र प्रातिपदिकाः, प्रातिपदिक संज्ञकाः भवन्ति। अतएव प्रातिपदिक निर्देशः अयम्। प्रातिपदिक निर्देशाः अर्थतन्त्राः भवन्ति, अर्थात् अर्थं तत्र अर्थवन्तः सन्तः एव तत्र ते प्रातिपदिक संज्ञकाः भवितुमर्हन्ति। न काञ्चित् प्राधान्येन विभक्तिम् आश्रयन्ति। तर्हि प्रातिपदिकेभ्यः केवलम् एका काचन विभक्तिः एवं तत्र न विधीयते, अपि तु सर्वाः विभक्तयः तत्र विधीयन्ते। अतः तत्र प्रातिपदिक कार्ये निर्दिष्टे यां यां विभक्तिम् आश्रयितुं बुद्धिः उपजायते, अर्थात् यस्याः विभक्तेः विधानस्य तत्र आकांक्षा भवति, सा सा विभक्तिः तस्मात् प्रातिपदिकात् तत्र विधीयते। तेन तन्निमित्तकानि यानि यानि कार्याणि सन्ति तानि सर्वाणि भवन्ति। अतः स्वयमेव तानि कार्याणि स्युः, विधिग्रहणम् अत्र न करणीयम्, अनेन सूच्यते। भाष्यकारः यद्यपि एतानि सर्वाणि प्रयोजनानि निराकृतानि भवन्ति, तथापि तत्र अन्यत् प्रयोजनं प्रस्तौति। इदं तर्हि प्रयोजनं विधिमात्रे स्थानिवत् यथा स्यात्। अत्र यह विधिः वर्तते, तो सर्वेषु विधिषु स्थानित भावः स्वीकरणीयः। अस्माद्धेतोः अत्र विधिग्रहणम् आवश्यकं भवति विधिमात्रे। तो अनाश्रीयमाणायाम् अपि प्रकृतौ, तो अनाश्रीयमाणायाम् अपि प्रकृतौ कुत्र यत्र प्रकृतौ अनाश्रीय यत्र प्रकृतेः आश्रयेण न भवति तत्रापि स्थानिभावः स्यात्। यथा वायव्योः अध्वर्योः लोपवर्य इति यः लोपः प्राप्नोति। वायुशब्दः अध्वर्युशब्दः, तत्र वायुशब्दादपि अध्वर्युशब्दादपि यदा ओस् प्रत्ययः भवति, ओस् विभक्तिर्भवति, तत्र यणि सति अत्र वायव्योः अध्वर्योः इति भवति। अत्र वकारे परे अत्र यकारस्य लोपवृत्ति लोपः प्राप्नुयात्, किन्तु यदा स्थानित भावः क्रियते तर्हि वकारस्य स्थाने यदा उत्तम आयाति तदा बलादित्वस्य अभावात् अत्र यकारस्य लोपः न भवति। अस्माद्धेतोः एषु सर्वेषु स्थलेषु
तत्र स्थानिद्वा विधानाय विधिग्रहणम् आवश्यकं भवति। एवमेव सर्वत्रापि बोध्यम्। तेन विविदिता चेचिता इत्यादौपि तथा भवितुमर्हेत्। अतएव भाष्यकारः अत्र विधिमात्रे स्थानिद्वयमिति एव रूपेण वदति। प्रश्नः भवति किम् एतस्य यत् प्रयोजनम् एवं भूतं यद् दत्तं वर्तते तत् प्रयोजनं स्वीकरणीयं वा न वा स्वीकरणीयम् इति प्रश्नः भवति। अस्ति प्रयोजनमेतत्? भाष्यकारः कथयति किं तर्हि इति, अर्थात् अवश्यमेव एतत् प्रयोजनम् आवश्यकम्। तो विधिमात्रे स्थानद्वा विधानाय अत्र अचः परस्मिन् पूर्वविधौ इत्यत्र विधिग्रहणम् आवश्यकं भवति। अत्र अपरोपि विचारः आयाति। अचः परस्मिन् पूर्वविधौ इति सूत्रस्वरूपं वर्तते, किन्तु किम् अपरविधौ अपि स्थानिद्भावः भवितुम् अर्हति न वा इति विचारः करणीयः। वार्तिककारः अत्र वार्तिकं प्रस्तौति। अपरविधाविति तु वक्तव्यम्, अर्थात् अपरविधौ यथा अत्र अर्थः भवति सूत्रस्य परनिमित्तोजादेशः स्थानिव स्यात् स्थानिभूतादजः पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये। यदा अपरविधि इति स्यात् अत्र तो परनिमित्तोजादेशः स्थानिव स्यात् अपरविधौ स्थानिभूतादजः अपरविधौ कर्तव्ये। एतदपि सूत्रार्थः, अयमपि सूत्रार्थः स्यात्। किन्तु प्रश्नः भवति यत् किम् एतस्य प्रयोजनं वर्तते न वा, अपरविधौ इति वक्तव्यं वा न वा वक्तव्यं। यद् वार्तिककारः अत्र प्रस्तौति तत्र एतस्य आवश्यकता अस्ति वा न वा इतावद् विचारः भवति। किं प्रयोजनं? स्वविधौ अपि स्थानिद्भावः यथा स्यात्। स्वविधौ अपि, स्वविधौ इत्यस्य किं तात्पर्यम्? अत्र स्वशब्देन स्थान्यादेशः कथ्यते। तो अपरविधौ इति तु वक्तव्यम् इति कृत्वा तत्र स्वविधौ स्थानिद्भावस्य यानि प्रयोजनानि सन्ति तेषां तत्र विचारः करणीयः। यद्यपि भाष्यकारस्य वार्तिककारस्य वा यत् एतत् प्रयोजनम् अत्र दत्तं तत् सिद्धान्ततः सिद्धं नास्ति, तथापि तत्र विचारस्तु भवितुमर्हत्येव इति कृत्वा एवं भूतः विचारः भवति। प्रश्नः भवति कानि पुनः स्वविधौ स्थानिद्भावस्य प्रयोजनानि? स्वविधौ स्वस्य विधेः विषये स्थानिद्भावस्य प्रयोजनं कथं भवति, कुत्र वा भवति, कथं भूत एतत् उदाहरणं वर्तते। भाष्यकारकस्य अस्ति उदाहरणम्। आयन् आसन् धिन्वन्ति कृण्वन्ति दध्यत्र मध्वत्र चक्रतुः चक्रुः। एतानि प्रयोजनानि अपरविधौ विषये दत्तानि सन्ति। कथं भवन्ति तावत् क्रमशः विचारः भवति। तत्र इणगतौ धातोः लङ् लकारे प्रथम पुरुष बहुवचने तत्र आयन इति रूपं भवति। तत्र इण धातुः, तस्मात् तत्र लङ् लकारः, बहुवचने तत्र झी प्रत्ययः, तत्र ई ल इत्यवस्थायां लुङ् लङ् दृष्टिदात्ता इति सूत्रेण यद्यपि अडागमस्य प्राप्तिर्भवति किन्तु तं प्रबाद्य अत्र आड्जादिन सूत्रेण आडागमो भवति। तेन आ ई ल इति भवति। भौतविवक्षां झी प्रत्यय झी इत्यस्थाने अन्त आदेशः, तेन आ ई अन्ति इति भवति। इत्यस्य सूत्रेण इकारस्य लोपः, तकारस्य संयोगान्त लोपः। अनन्तरम् अत्र शप प्रत्ययः भवति। अधिप्रवृत्तिभ्यः शप इत्यनेन शपः लुग् भवति।
आ इ औन् इत्यवस्थायां यणिष्यति आयन इति रूपं निष्पद्यते। एवमेव अस् भूवि धातुः अत्रापि लङ्लकारः आडागमः तत्र आ अस् ला इति भवति लास्थाने अत्र झि प्रत्ययः इतस्य इकारस्य लोपः तकारस्य योगान्त लोपः शपः तत्र अद्वृत्तिन लोपः भवति। एकं सूत्रं वर्तते अस्य च प्रक्तेः सूत्रेण धातोः अस् धातोः यः अकारः तस्य लोपः भवति तेन अस अन् इति भवति वर्णसमिले आसन् इति भवति। एवं धिन्वन्ति अत्र धी धातुः क्री धातुः लट् लकार प्रथम पुरुष बहुवचने झि प्रत्ययः अत्र श्नु भवति स्वादिभ्यः श्नु अत्र धी श्नु अन्ति क्री श्नु अन्ति श्नु इत्यत्र षकारस्य लोपः धीनु अन्ति कृणु अन्ति अत्र यणिष्यति धिन्वन्ति कृण्वन्ति इति रूपं भवति। दधि अत्र मधु अत्र अत्रापि यणिष्यति दध्यत्र मध्वत्र। क्री धातोः लिट् लकारे प्रथम पुरुषे तत्र द्विवचने बहुवचने चक्रु चकार चक्रतुः चक्रु चक्रतुः चक्रु इति रूपं वर्तते। एवं तत्र रूपाणां स्वरूपं वर्तते। तो अत्र किं भवति अत्र इण् धातोः यस् अस् धातोः यण् कृते अथ च तत्र अस्य प्रत्यये सूत्रेण अस् घटकस्य अकारस्य लोपे कृते सति अत्र अनजादित्वं भवति। अर्थात यदा इण् धातोः झि प्रत्ययः तत्र लङ्लकारः क्रियते अस् धातुः लङ्लकारः क्रियते लकार स्थाने पूर्वं तत्र झि प्रत्ययः तत्र अन्त आदेशः सर्वं तत्र कृत्वा यणिष्यति यन् इति अवस्थायाम् अस्य सुकृत अकारस्य लोपे तत्र सन् इत्यवस्थायाम् अत्र आड्जादीनां सूत्रेण तत्र आडागमनं भवितुमर्हति अजादित्वाभावात्। किन्तु यदा स्थाने भावः क्रियते तो स्थाने भावेन तत्र अजादित्वम् आदाय तत्र आडादीनां सूत्रेण आडागमः क्रियते। तो अत्र अपर विधौ कर्तव्य वर्तते। असास्थाने भूतादचः अत्र स्वविधौ कर्तव्य अपर विधौ नाम स्वविधौ कर्तव्य पूर्वविधौ नहीं अपर स्वविधौ स्वविधि तत्र स्वस्य विधि विषये एव तत्र स्थानिभावः भवति। एवमेव अत्र धिन्वन्ति कृण्वन्ति इत्यत्र यणादेशे कृते सति अत्र यणादेश यतो हि श्नुः तत्र यणादेशे कृते सति बलादिलक्षण इट् प्राप्नोति। तत्र इट् परस्तत् किन्तु स्थानिद्भावे न भवति एवं रूपेण अत्र विचारः वर्तते। तो एवं उभयत्र एवं स्वरूपं वर्तते। एवं किं तत्र एवं विचारः भवति तत्र धिन्वन्ति कृण्वन्ति विषये तत्र तावत् ध्यानं देयं वर्तते। यतो हि अत्र यः विचारः अस्माभिः प्रयुक्तः तत्र विहितः तत्र कश्चन दोषः भवति। किन्तु अत्र पुनः अपि तत्र धिन्वन्ति इत्यत्र तर्हि अत्र इडागमः प्राप्नोति किन्तु स्थानिद्भावश्चेत् क्रियते तर्हि स्थानिभावः सत्त्वात् अत्र बलादित्वं न जायते तेन अत्र इडागमः न भवति। अत्रापि धिन्वन्ति कृण्वन्ति इत्यत्रापि स्वविषये एव स्थानिद्भावः क्रियते।
एवं दध्यत्र मध्वते तत्रापि तत्र यणादेशे कृते संयोगान्तस्य लोपः यत्र संयोगान्त लोपः प्राप्नोति किन्तु स्थानित भावः क्रियते तर्हि तस्य सह दोषः न भवति। अतः अत्रापि स्वविधौ स्थानित भावस्य स्थितिः वर्तते। एवमेव चक्रतुः चक्रु अत्र यणादेशे कृते अनस्त्वात् अत्र दुर्वचनं न प्राप्नोति। तो दुर्वचनं कथं न भवति, यतोहि अत्र यद्द्वित्वं भवति तत्र एकाच, तो यह एकाच धातु भवति, तत्रैव द्वित्वं भवति। अत्र तत्र द्वित्वं कथं स्यात्, यतोहि अत्र यदा तत्र यणि सति अत्र तस्य अच्त्वमेव नश्यति। कथं नश्यति, यतो क्री घटकः एव ऋकारः, तत्र अत्र ऋकारस्य यणि सति अत्र रेफा भवति चेत् तर्हि अच्त्वं न भवति। अतः साकचकस्य एव द्वित्वविधानात् अत्र द्वित्वस्य आपत्तिर्न भवितुमर्हति। अतः अत्रापि तत्र यण तत्र स्थानिभावः क्रियते, स्थानिभावात् साचकत्वं सम्पाद्य तत्र यणिसति चक्रतुः चक्र इति रूपं जायते। एतानि अत्र प्रयोजनानि दत्तानि सन्ति अपरविधौ इत्यस्य। अत्र भाष्यकारः वदति भवतु न एतानि उदाहरणानि अपरविधौ इत्यस्य भवितुमर्हन्ति, किन्तु केचन दोषाः अपि वर्तन्ते। तो दोषाणां परिमार्जनं कथं स्यात् इतावत् विचार्यते। यत् तर्हि स्वविधौ अपि स्थानं भवति, द्वाभ्यां देयं लवणो अत्रापि प्राप्नोति। तो द्वाभ्याम् इत्यत्र आत्वस्य स्थानिभावात् दीर्घत्वं न प्राप्नोति। अत्र यतो हि स्थानिभावः भवति तत् इकारः स्यात्, तेन दीर्घः तत्र द्वाभ्याम् इति न स्यात्। यतो हि अत्र द्विशब्दः अत्र किं नाम तत्र आत्वे सति अत्र द्वाभ्याम् इति भवति, तो आत्वस्य स्थानिभावात् दीर्घत्वं न प्राप्नोति। एवं देयम् अत्र यः ईकारः सञ्जातः तस्य ईत्वस्य स्थानिभावात् अत्र गुणः न स्यात्। एवं लवणो अत्रापि यः तत्र अवादेशः वर्तते तत्र गुणः भवति, अत्रापि गुणः, तो गुणे कृते सति अत्र अत्रापि लो इत्यस्य अवादेशः न प्राप्नोति। अत्र तत्र लु इति स्थानिभावेन स्यात्, देम इत्यत्र दा इति रूपं स्यात् तस्य। तदा उच्यते नैष दोषः स्वाश्रया एते विधयः भविष्यन्ति। अर्थात अत्र द्विशब्दम् उद्दिश्य तत्र आत्वं विधीयते, एवं दा धातुम् उद्दिश्य तत्र ईत्वं विधीयते। एवं लु इत्यत्रापि यः गुणः भवति सोऽपि तथैव वर्तते। तो स्वाश्रया एते विधयः भविष्यन्ति, तत्र न कश्चन दोषः। तर्हि अत्र विचारः भवति भवतु नाम यानि प्रयोजनानि तानि दत्तानि, तेषां तत्र विचारोऽपि सञ्जातः। यानि यानि तत्र अनिष्ट प्रतिपादिकानि तत्र उदाहरणानि तेषां निराकरणमपि जातम्। तर्हि मन्ये सिद्धान्ततया अपरविधौ इति वक्तव्यम् एतस्य वचनस्यापि स्वीकारः आवश्यकः भवति इति प्रतीयते। अतः भाष्यकारः पृच्छते तत्तर्हि अपरविधौ इति वक्तव्यं वा न वा वक्तव्यम् इति प्रश्नः भवति। भाष्यकारः समाददाति न वक्तव्यं पूर्वविधौ इत्येव सिद्धम्। अर्थात पूर्वविधौ केवलम् एतदेव सूत्रस्य स्वरूपं स्वीकरणीयम्, अतः परस्मिन् पूर्वविधौ अपरविधौ इति न स्वीकरणीयम्। कथं न पूर्वग्रहणेन आदेशः विसम्बध्यते अजादेशः परनिमित्तकः पूर्वस्य विधिं प्रति स्थानिवत् भवति। किं कुतः पूर्वस्य आदेशादि किं तर्हि अत्र न पूर्वग्रहणेन आदेशः विसम्बध्यते। यदा पूर्वग्रहणः भवति तदा आदेशः तत्र सम्बद्धः भवति। अजादेशः परनिमित्तकः पूर्वस्य विधिं प्रति स्थानिवत् भवति। एवं तत्र अर्थस्वरूपं भवति। तो तत्र प्रश्नः भवति अत्र अजादेशः
परनिमित्तकः पूर्वस्य विधिं प्रति स्थानितो भवति। तो अत्र पूर्वस्य विधिं प्रति तो कुतः पूर्वस्य तत्र भवति? आदेशात् पूर्वस्य इति जायते। किं तर्हि निमित्तम् अभिसंबध्यते? अजादेशः परनिमित्तकः पूर्वस्य विधिं प्रति स्थानी भवति। कुतः पूर्वस्य? निमित्तात् पूर्वस्य। अर्थात निमित्त विषये तत्र भवति अत्र विकल्पद्वयम्, आदेशात् पूर्वस्य निमित्तात् पूर्वस्य। तर्हि कस्य ग्रहणम् अत्र करणीयम्? अत्र विचारः भवति। अथ निमित्ते अभिसंबध्यमाने यत् तदस्य योगस्य मूर्धाभिषिक्तम् उदाहरणं भवति तदपि संगृहीतं भवति। मूर्धाभिषिक्तम् इत्यस्य किं न? अवश्यतया स्वीकरणीयं यत् प्रयोजनं तत् प्रयोजनं मूर्धाभिषिक्तो इति पदेन उच्यते इति। मूर्धाभिषिक्त इत्यस्य स्वरूपं वर्तते। तेन अत्र निमित्ते विसंबध्यमाने यत् तस्य योगस्य मूर्धाभिषिक्तम् उदाहरणम् अर्थात आवश्यकम् उदाहरणं वर्तते तदपि संगृहीतं भवति। तस्यापि ग्रहणं कर्तुं शक्यते। किं पुनस्तत्? पट्व्या मृद्व्या। अत्र पटु शब्दः मृदु शब्दः स्त्रीत्व विवक्षां भवतो गुणवचना इत्यनेन घिष्यति पट्वी मृद्वी इति सिद्ध्यति। तत्र टा विभक्तौ सत्यां पट्वी आ मृद्व्या अत्र यणिसति पट्व्या मृद्व्या इति रूपं भवति। अत्र निमित्तात् यदा एवं स्वीक्रियते यत्र परनिमित्तो अजादस्थानि भूतादचः पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये तस्थानि भूतादचः अत्र निमित्तात् स्वीक्रियते तर्हि पट्व्या मृद्व्या अनयोः अपि तत्र ग्रहणं भवति। कथं ग्रहणं भवति? अत्र यतो हि अत्र पटु इ आ इत्यवस्थायां पर्यणादेशेन आकारस्य व्यवधानात् अत्र तत्र परयणादेशः पूर्वं भवति अनन्तरं तत्र पश्चात् भवति। तो अत्र परयणादेशे तत्र आकारस्य व्यवधानं भवति। तेन अत्र पटुघटकः यः उकारः तस्य यणादेशः न स्यात्, किन्तु अत्र पूर्वनिमित्तस्थाने भूतात् तत्र निमित्तात् इत्थं स्वीक्रियते तदा कश्चन दोषः न भवति। एवं रूपेण विचारः कश्चन तत्र सञ्जातः। भाष्यकारः कथयति बाढं संगृहीतं भवति। ननु च इकार यणा व्यवहितात् नासो निमित्तात् पूर्वो भवति। किन्तु यदा इकारः यणः तस्य व्यवधानं भवति तर्हि असो निमित्तात् पूर्वः न भवति। तदा उच्यते व्यवहिते पूर्व शब्दः वर्तते। अर्थात केवलं तत्र अव्यवधानेन यत् पूर्वं वर्तते तत्रैव पूर्व शब्दस्य प्रयोगः न भवति, अपि तु व्यवहिते पूर्व शब्दस्य प्रयोगः भवति। यथा पूर्वं मथुरायाः पाटलिपुत्र, तो मथुरा पाटलिपुत्रयोः मध्ये यद्यपि अनेकानि स्थानानि सन्ति तथापि तेषां स्थानानां व्यवधाने सत्यपि मथुरायाः पाटलिपुत्रस्य पूर्वत्वकथनं तत्र न बाधते। तस्माद् हेतुः व्यवहितेषु अत्र प्रयोगात् तथा कर्तुं शक्यते, तथैव अत्रापि कर्तुं शक्यते। भाष्यकारः पुनः तत्र स्वकीयं पक्षं स्थापयति। पूर्वं पक्षमिति आदेशतः न तु निमित्तात्, अथवा पुनरसु आदेशः एव अभिसंबध्यते। तत्र कथं यानि स्वविधौ स्थानिभावस्य प्रयोजनानि तेषां कथं स्वरूपं स्यात् एवं रूपेण तत्र ज्ञातम्। अनेन ज्ञायते यत् आदेशतः यत् कथनं वर्तते तत् एतत् सर्वमपि कथनम् एकदेशी परभाष्यं वर्तते, अर्थात् सिद्धांत भाष्यं नास्ति। अस्मात् हेतोः एतत् सर्वमपि यत् वाग्विलसितं वर्तते तत्र केवलं सामान्य विचारपरमेव सिद्धान्तं नास्ति। भाष्यकारः तत्र यानि प्रयोजनानि अपर विधौ इत्यस्य विषये दत्तानि तेषां निराकरणं विदधाति। नैतानि सन्ति एतानि प्रयोजनानि, ये तावत् आयन् आसन् धिन्वन्ति क्रीडन्ति। अत्र उच्यते विधि शब्दः। विधीयते इति विधि, विधीयते यः सः विधि। अत्र विधि शब्दस्य विधि अर्थात् विपूर्वक धाधो यः की प्रत्ययः सः कस्मिन् अर्थे विहितः वर्तते?
तत्र कर्म साधने भाव साधने तत्र अर्थात कर्मणि की प्रत्ययः भावे की प्रत्ययः विधीयते इति विधि विधीयते यः सः विधि एवं रूपेण विधीयते यः सः विधि यदा एवं रूपेण उच्यते तदा कर्म साधन अर्थात कर्मणि की प्रत्ययः यदा विधीयते इति विधि उच्यते तदा भाव साधन अर्थात भावे अर्थे अत्र की प्रत्ययः। तो अयम विधि शब्दः अस्त्येव कर्म साधना विधीयते इति विधि अर्थात विधीयते यः सः विधि अस्ति च भाव साधन विधानम विधि। तो तत्र कर्म साधन से विधि शब्द से उपादाने न सर्वम इष्टम संगृहीतम इति कृत्वा भाव साधन से विधि शब्द से उपादानम विज्ञास्यते। अर्थात कर्म कर्मण यदा की प्रत्यय क्रियते तर्हि सर्वेषां विधीनां ततः संग्रहणं न भवितुमर्हति इति कृत्वा सामान्य रूपेण भाव साधन विधि शब्द से ग्रहणम् अत्र क्रियते विधानं विधि। तो पूर्वस्य विधानं प्रति पूर्वस्य भावं प्रति पूर्वः स्यात् इति स्थानित भाव भवति। अर्थात पूर्वस्य विधानं प्रति पूर्वस्य भावं प्रति पूर्वः स्यात् अर्थात पूर्वः स्यात् इति अर्थः स्थानिवत् भवति इत्यर्थः। अत्र आयन इत्यत्रापि अनेनैव पूर्वद्भावः पूर्वेपि तत्र स्यात् स्थानिद्भावः आसन इत्यत्रापि स्यात् तर्हि न कश्चन दोषः। एवं आठ भविष्यति इट् च न भविष्यति आसीत् इत्यत्र इट् न भविष्यति तत्र धिन्वन्ति कृण्वन्ति तत्र इट् न भविष्यति अथ च अत्र आठ भविष्यति आयन आसन इत्यत्र स्थानिद्भावेन। दध्यत्र चक्रुतुः चक्रुः इति परिहारं वक्ष्यति अर्थात अग्रे तत्र एतेषु प्रयोजने एतेषां प्रयोजनानां विषये तत्र विचारः भवति अतः एव अत्र नोच्यते इति भगवता भाष्यकारस्य कथनं वर्तते। अग्रे तत्र एतस्य सूत्रस्य प्रयोजन विषये विचारः यत् एतत् सूत्रं वर्तते अचः परस्मिन् पूर्वविधौ इति सूत्रम् आवश्यकम् अस्ति न वा इति विचारः प्रजायते। कानि पुनः अस्य योगस्य प्रयोजनानि। अत्र भाष्यकारः वार्तिककार श्लोकवार्तिकं प्रस्तौति। स्तोष्याम्यहं पादिकमौदवाहिं ततश्वभूते शातनीं पातनीं च नेतारावगच्छतं धारणीं रावणीं च ततः पश्चात् स्रंस्यते ध्वंस्यते च। एतानि उदाहरणानि सन्ति। इह तावत् पादिकम् औदवाहिं शातनीं पातनीं धारणीं रावणीं एतानि उदाहरणानि एतस्य सूत्रस्य प्रयोजन विषये दत्तानि सन्ति। तत्र कथं तत्र विचारः पूर्वं पादिकम् इति विषये विचरते। अत्र पाद शब्दात् अत्र ठन् प्रत्ययः भवति। पादः अस्ति अस्य अति इनि ठनौ इति सूत्रेण अत्र ठन् प्रत्ययः। तो पाद ठन इत्यवस्थायाम् अत्र किं भवति अत्र ठस्येकः इति सूत्रेण अत्र इक् भवति। पाद घटक दकारस्य हकारः तो भसंज्ञां जातं यस्य अकारस्य लोपे वर्ण सम्मेलने कृते सति पादिक शब्दः स्वादिकार्ये सति पादिक इति भवति। एवं उदवाह इति शब्दः उदवाह इति शब्दात् अत्र उदकं वहति इति विग्रहे अत्र अण् प्रत्ययः भवति। अण् सत्रे अत्र औदवाहिम् इति रूपं जायते आदिवृद्धौ सत्याम्। एवं अत्र शातन शब्दः पातन शब्दः अत्र गौरादिगणे तेषां पाठः वर्तते। तेन ङीप् प्रति गौरादिभ्यश्च इति सूत्रेण ङीप् विशति शातिनी पातिनी इति भवति। एवं एतेषां तत्र स्वरूपं वर्तते। अग्रे एतेषां विषये तत्र विचारः जायते। पादिकम् इत्यत्र यतोहि अत्र यस्य अकारस्य लोपः भवति तो अकारस्य लोपे सति पाद इको इत्यवस्थायाम् अत्र
पाद इति शब्दस्थाने पदभावस्य प्राप्ति स्यात्। एवमेव अत्र औदवाहिम इत्यत्रापि औदवाह इ इत्यवस्थायाम् अत्र किं भवेत्? अत्र ऊठ स्यात्। वाह ऊठ इत्यनेन ऊठ ऊठ इत्यस्य संप्रसारणस्य प्राप्ति स्यात्। एवं शातनीं पातनीम् इत्यत्रापि यदा आकारस्य लोपः भवति तो आकारस्य लोपे कृते अत्रापि यतोहि यदा ङि प्रत्ययः क्रियते प्रभसंज्ञायां जातायां यस्य आकारस्य लोपः भवति तो आकारस्य लोपे सति अत्रापि तत्र किं स्यात्? अत्र अकारस्य लोपे सति अत्र अत्रापि तत्र टी लोपः स्यात्। तो एवं अत्र एवमेव धारणीं रावणीम् इत्यत्रापि एवं एते विधयः प्राप्नुवन्ति, किन्तु यदा स्थानिभावः क्रियते तदा दोषः न भवति इति विचारः। अत्र धारण रावण शब्दात् तत्र इय प्रत्ययः वर्तते। एवं अत्र एवं भूतः विचारः। भाष्यकारः कथयति एतानि प्रयोजनानि न भवितुमर्हन्ति, नैतानि सन्ति प्रयोजनानि असिद्धवदत्राभावात् इत्यनेन अपि एतानि सिद्धान्ति। तात्पर्यं किम्? यतोहि अत्र असिद्धवदत्राभावात् असिद्धवदत्राभात् तेन कर्तव्याभियं प्रति यः तत्र कृताभिः वर्तते तस्य असिद्धता जायते। तो अस्माद् हेतोः यदा अत्र अकार लोपे कृते सति यदा पदभावस्य प्राप्तिः भवति, एवं अत्र ऊठ प्राप्तिः भवति, अल्लोपस्य प्राप्तिः भवति, टिलोपस्य प्राप्तिः भवति, तर्हि ते कृताभिः विधयः ये सन्ति ते असिद्धा भविष्यन्ति। तेन एतेषां समेषां सिद्धिः स्यात्। एतदर्थम् एतत् सूत्रम् आवश्यकं नास्ति। इदं तर्हि प्रयोजनं याज्यते वाप्यते। तो याज्यते वाप्यते अत्रापि णिलोपे कृते सति यजादीनां कित् असा वचिष्यति यजानां किति च अत्र यज धातोः वप धातोः अत्र संप्रसारणस्य प्राप्तिर्भवति। स्थानिकभावः न भवितुमर्हति। अर्थात् यदा स्थानिकभावः क्रियते तदा वचिष्यति यजानां किति सूत्रस्य प्राप्तिर्नैव जायते। भाष्यकारः कथयति यत् प्रयोजनं भवता दत्तं याज्यते वाप्यते एतद् प्रयोजनं नास्ति। कथम्? एतदपि नास्ति प्रयोजनं। यजादिभिरत्र कितं विशेषय्य यजादीनां यः कित्, तो अत्र कस्य यजादीनां कित्? यजादिभ्यः विहितः यः वर्तते सः कित् यदा भवति, न च अयं यजादिभ्यः विहितः। अत्र यजादिः विहितः अत्र याज्यते वाप्यते इत्यत्र किं तत्र यजादिभिः नैव विहितः। अस्माद् हेतोः अत्र यतो ण्यन्तेभ्यः विहितः यजादिभिः तत्र यज् धातोः तस्य विधानं नास्ति, अपि तु याजि धातोः वर्तते। अस्माद् हेतोः अत्र संप्रसारणं भवति। अग्रम तत्र अग्रे प्रयोजनं वर्तते। इदं तर्हि प्रयोजनं पट्व्या मृद्व्या इति। परस्य यणादेशे कृते पूर्वस्य न प्राप्नोति। यदा यतोहि पूर्वस्यापि यणादेशः परस्यापि यणादेशः। अत्र पटु इ आ मृदु इ आ इत्यवस्थायां परस्यापि यणादेशः प्राप्नोति, पूर्वस्यापि यणादेशे कृते प्राप्नोति। तो परस्य यणादेशः यदा भवति तर्हि पूर्वस्य न प्राप्नोति, यतोहि इकार यणाभ्यवधानं जायते, तेन स्थानिभावः भवितुमर्हति। अतः एतत् उदाहरणं भवितुमर्हति। भाष्यकारः कहति किं पुनः कारणं परस्य तावत् भवति न पुनः पूर्वस्य। यतोहि पूर्वयणादेशः पूर्वं स्यात्, अनन्तरं पर्यणादेशः स्यात्। अत्र न कश्चन दोषः। तर्हि किम् एवं भूतं कारणं यत् परस्य भवति
पूर्वस्य न भवति अत्रोच्यते नित्यत्वात्। यतोहि पर्यणादेशे कृते पूर्वयणादेशः न भवितुमर्हति, किन्तु पूर्वयणादेशे कृते सत्यपि पर्यणादेशः भवितुमर्हति। तर्हि अत्र नित्यः विधिः परः यणे भवति, तेन परत्वात् नित्यं बलवत् इति रीत्या अत्र पर्यणादेशः पूर्वं भवति। नित्यत्वात् पर्यणादेशः कृतेपि पूर्वयणादेशे प्राप्नोति अकृतेपि नित्यत्वात् पर्यणादेशः कृते न पूर्वस्य प्राप्ने स्थाने भवति एवं विचारः भवति। एतस्यापि प्रयोजनं खण्ड्यते, एतदपि नास्ति प्रयोजनम्। असिद्धं बहिरंगलक्षणमन्तरंगलक्षणे असिद्धत्वात् बहिरंगलक्षणस्य पर्यणादेशस्य अंतरंगलक्षणः पूर्वयणादेशो भविष्यति। अर्थात यह पूर्वयण वर्तते, पूर्वः यण वर्तते सः अंतरंगः, परः यण यः वर्तते स बहिरंगः। अस्माद्धेतोः अत्र परस्य यणादेशस्य तत्र असिद्धत्वात् पूर्वं पूर्वयणादेशः भवति असिद्धं बहिरंगमन्तरंगे इति परिभाषया, अनन्तरं पर्यणादेशः भवति, अतत्रापि न कश्चन दोषः। तदर्थम् एतस्य सूत्रस्य आवश्यकता नास्ति। तदा उच्यते अवश्यं चैषा परिभाषा आश्रयितव्या स्वरार्थं कर्त्र्या हर्त्र्या उदात्तेणो हल पूर्वात् इत्येश्वरो यथा स्यात्। तो अत्र कर्त्र्या हर्त्र्या इत्यत्र स्वरस्य करणाय एतत् सूत्रम् आवश्यकं भवति। तो अनेनापि सिद्धः स्वरः, अर्थात अनेनापि सः स्वरः सिद्धः भवति। यदा अत्र व्यवस्थानिभावे कृते सति सः स्वरः भवति एवं रूपेण अत्र एतत् सूत्रस्य प्रयोजनम् अत्र दत्तम्। अनेनापि सिद्धः स्वरः कथम्? आरभ्यमाणे नित्योऽसौ। तात्पर्यं किम्? अर्थात एतत् सूत्रम् अचः अचः परस्मिन् पूर्वमिति सूत्रं विनापि अत्र स्वरः सिद्धः भवितुमर्हति। कथं भवितुमर्हति? आरभ्यमाणे नित्योऽसौ। आरभ्यमाणे तस्मिन् योगे नित्यः पूर्वयणादेशः कृते पर्यणादेशे प्राप्नोति अकृतेपि। यथा आरभ्यमाणे तस्मिन् योगे नित्यः पूर्वयणादेशः कृतेपि पर्यणादेशे प्राप्नोति अकृतेपि। पर्यणादेशोऽपि नित्यः कृते पूर्वयणादेशे प्राप्नोति अकृतेपि। अर्थात उभयोः तत्र नित्यत्वं भवति। तर्हि किं करणीयं? परश्चासौ व्यवस्था, व्यवस्थया चासौ परः, अर्थात व्यवस्थया चासौ परः यणादेशः भवति। युगपद संभवो नास्ति युगपद, अर्थात तत्र एक कालावच्छेदेन उभयोः यण विध्योः तत्र संभवः नास्ति। तेन किं भवति? बहिरंगेण सिद्ध्यति। पूर्व तत्र सिद्धं बहिरंगमन्तरंगे अर्थात सिद्धं बहिरंगलक्षणमन्तरंगे इत्येन सिद्ध्यति। एवं तर्हि यह अत्र उदात्तयण तदाश्रयः स्वरः भविष्यति। तो अत्र पूर्वयणः अन्तरंगः, पर्यण वर्तते बहिरंगः, तेन अन्तरंगस्य पूर्वयणः विधानात् अत्र स्वरविधि भवति। ईकार्यण विहितान् न प्राप्नोति, तर्हि तत्र ईकारेण विधान न प्राप्नोति तथा स्वरस्य विधानं न भवितुमर्हति। तदा उच्यते स्वरविधौ व्यञ्जनम् अविद्यमानवत् भवति। स्वरविधौ यथा क्रियते तर्हि मध्ये ये व्यञ्जनवर्णाः सन्ति तेषां व्यवधाने सत्त्वपि तत्र तत् स्वरकार्यं भवति। कथं? तेषाम् अविद्यमान भाव तत्र अविद्यमानवत् भावात् एतत् सूत्रं वर्तते स्वरविधौ व्यञ्जनम् अविद्यमानवत्। तो अनेन अत्र तेषां विद्यमानत्वस्य सत्त्वात् तत्र व्यवधानं नास्ति, फलतः तत्र स्वरविधानं भवितुमर्हति। तेन किं करणीयं? सा तर्हि एषा परिभाषा कर्तव्या, एषा परिभाषा स्वीकरणीया इत्यर्थः। न चेयमपि अर्थात स्वरविधौ व्यञ्जनम् अविद्यमानवत् एषा परिभाषा स्वीकरणीया इत्यर्थः। तदा पुनः प्रश्नः भवति न चेयमपि कर्तव्या सिद्धम् असिद्धं बहिरंगलक्षणमन्तरंगलक्षणे इति। तदा उच्यते आम सापि स्वीकरणीया। बहु प्रयोजन एषा परिभाषा, अर्थात एतस्याः परिभाषायाः अनेकानि प्रयोजनानि सन्ति। फलतः अवश्यम् एषा कर्तव्या, एषा परिभाषा अवश्यमेव स्वीकरणीया। अपि च एषा परिभाषा
तत्र केवलं वचने नैव न सिद्धा भवति, अपितु लोकतः अपि एषा परिभाषा सिद्धा वर्तते। कथं वर्तते? प्रत्यंगवर्ती लोको लक्ष्यते। प्रत्यंगवर्ती अर्थात प्रत्यासन्नवाची च प्रत्यंग शब्द होती। अंग शब्देन अत्र प्रत्यासत्ति ही लक्ष्यते। यतो हि अंगानां प्रत्यासन्नत्वात् अत्र प्रत्यंग इति शब्दस्य तत्र अव्ययीभावः अंगांगं प्रति प्रत्यंगम् इति। तो तत्र स्वरूपं किं वर्तते? अर्थात तस्य जनस्य यत् पूर्वं करणीयं वर्तते सम्यक्तया तत् अंतरंगम्, तदपेक्षया यत् पूर्वं पश्चादपि करणीयं भवति तद् बहिरंगं वर्तते। यथा पुरुषोऽयं प्रातरुत्थाय यानि अस्य प्रति शरीरं कार्याणि तानि तावत् करोति। यदा कश्चन प्रातः जागर्ति पूर्व नित्या क्रियादिकं स्नानान्त क्रियां विदधाति, संध्यावन्दनादिकं वा विदधाति चेत् करोति सः। अनन्तरं किं करोति? अर्थात् तस्य शरीर सम्बन्धीनि यानि कार्याणि सन्ति तानि सर्वाणि कार्याणि सम्पाद्य अनन्तरं सुहृदां कार्यं करोति। यस्य सुहृद तत्र तस्य ये अतिशयाः तत्र स्नेहपात्राणि सन्ति तेषां कार्यं विदधाति। ततः सम्बन्धिनां, ततः ये सम्बन्धिनः तेषां कार्यं करोति। एवमेव तत्र प्रातिपदिक विषय तथैव भवति। प्रातिपदिकं चापि उपदिष्टं सामान्य भूते अर्थे वर्तते। प्रातिपदिकस्य यः मुख्यः अर्थः वर्तते तस्मात् अर्थे वर्तते। तो सामान्य वर्तमान से व्यक्ति रूप जायते, तो सामान्य वर्तमान से व्यक्ति उपजायते। व्यक्तस्य सतो लिंग संख्यायाभ्याम अन्वितस्य बाह्येन अर्थेन योगो भवति। यदा तस्य यः मुख्यार्थः प्रातिपदिकस्य तस्य यदा तत्र ज्ञानं भवति तर्हि तदेव व्यक्तत्वं तस्य वर्तते। व्यक्ते तो व्यक्तस्य सतः लिंग संख्याभ्याम अन्वितः यः सः पुल्लिङ्गः वा वर्तते, सः एकः वर्तते, द्वौ वा वर्तते, त्रयः वा वर्तन्ते, तद् लिंग संख्याभ्याम सः तत्प्रातिपदिकम् अन्वितं भवति। तो लिंग संख्याभ्याम यतो हि तत्र प्रातिपदिकस्य तत्र पंच अर्थाः वर्तन्ते, जाति व्यक्ति लिंग संख्या कारक। तो जाति व्यक्त्योः पूर्वं तत्र पूर्वं जाति रूपेण तिष्ठति, अनन्तरं व्यक्तेः सम्बन्धे सति तत्र जाति व्यक्तित्वं भवति। अतएव व्यक्तस्य इति लिखितं वर्तते। अनन्तरं किं भवति? तत् व्यक्तस्य अर्थात जाति व्यक्ति इत्युभयान्वितस्य प्रातिपदिकस्य पूर्वं लिंगेन अन्वयः पश्चात् संख्यया अन्वयः। लिंग संख्याभ्यान्वितस्य बाह्येन अर्थेन कारकेण सह तस्य योगः भवति। तो ययैव च आनुपूर्व्या अर्थानां प्रादुर्भावः तैव शब्दानामपि। यथार्थ यया रूप्यानुपूर्व्या अर्थानां प्रादुर्भावः भवति जाति व्यक्ति लिंग संख्या कारक रूपेण एवं रूपेण शब्दानामपि तथैव स्थितिर्भवति। तो तद्वत् कार्यैरपि भवितव्यम्, अर्थात् यादृशः सम्बन्धः भवति तेन रूपेण कार्याणामपि सम्बन्धः भवति इति एषा रीतिः। तो इत्थं तत्र परिभाषाद्वयमपि भाष्यकारेण तत्र सम्यक्तया स्वीकृतं वर्तते। अग्रे पुनः एतस्य सूत्रस्य प्रयोजनं प्रस्तौति भाष्यकारः। इमानि तर्हि प्रयोजनानि पठयति अवधीत बहुखट्वकः। कथम एतानि प्रयोजनानि सन्ति? तो पठयति लघयति णिचि लोपे कृते अत उधाय इति वृद्धि प्राप्नोति स्थाने धावान् न भवति। यथा पट धातु, तो पट धातु पठयति इति भवति, तत्र एवं लघयति इति वर्तते। तो अत्र पठयति लघयति इत्यत्र यदा अत्र णि लोपे कृते णिचि परे जरा टी लोपः भवति, अर्थात पटु शब्दः लघु शब्दः। पटु इव आचरति पठयति, लघु इव विचारति लघयति। अर्थात णिच् प्रत्ययः भवति तर्हि तस्मिन् तत्र पटु घटकस्य उकारस्य लघु घटकस्य उकारस्य
यदा टिलोपः भवति तो टिलोपे कृते सति अत्र अत उबधा इति सूत्रेण वृद्धिः करणीया तेन पाठयति लाघयति इति रूपं स्यात् किन्तु स्थाने भावः क्रियते स्थाने भावस्य सत्त्वात् अत्र मध्ये तत्र उकार सत्त्वात् अत्र अत उबधा इति सूत्रस्य प्रवृत्तिर्नैव जायते तो एतत् सूत्रस्य प्रयोजनं भवितुमर्हति एवमेव अवधीत इत्यत्रापि वर्तते अवधीत इत्यत्र यतोहि बध धातुः वर्तते हन धातुः वर्तते तत्र लुङ् लकारे बधादेशः भवति अवध ति इति भवति अत्र किं नाम तत्र बधे तत्र अकारान्तः तत्र अकारस्य लोपः भवति यदा अत्र चिलि भवति सिज् भवति इडागमः भवति अस्य विपरीते तत्र ईडागमः भवति ईट् इति सूत्रेण तत्र सिचः लोपः भवति न अवधीतः भवति अत्र यदा अकारस्य लोपः अतो हलादेर्लघो इति सूत्रेण तत्र वृद्धिः करणीया स्यात् किन्तु स्थाने वृद्धिर्न भवति एवमेव बहुखट्वकः इत्यत्र अत्र आपोन्यत्र इति ह्रस्वे कृते ह्रस्वान्तेन्त्यात् पूर्वम् इत्यनेन स्वरः प्राप्नोति किन्तु यत्र स्थानिद्भावः भवति तर्हि सः स्वरः न वर्तते एतानि सर्वाणि प्रयोजनानि अत्र दत्तानि सन्ति तेषु प्रयोजनेषु सत्सु अत्र एतत् यत् सूत्रं वर्तते तत्सूत्रम् अवश्यमेव स्वीकरणीयम् इति एवं भूतः विचारः अत्र आगच्छति अत्र स्थानिद्भाव प्राप्तौ तत्र अनेकानि अनिष्टानि अपि भवितुमर्हन्ति यावत् तत्र इष्टस्य प्राप्तिः अनिष्टस्य परिहारः इति आवश्यकं भवति कस्यचित् वचनस्य स्वीकारे विषये तो अनिष्टानां परिहारः भवतु इष्टानां तत्र स्वीकारः भवतु एतदर्थमेव यदा एतत् सर्वं जायते तदा तद्वाक्यं तत्र स्वीक्रियते सिद्धान्ततया अधुना तु एतस्य सूत्रस्य यानि प्रयोजनानि तानि तत्र दत्तानि भाष्यकृता तानि स्वीकृतान्यपि सन्ति किन्तु यानि अनिष्टानि सन्ति तेषाम् अनिष्टानां तत्र विचारः अधुना नैव सञ्जातः तेषां विचारः अग्रे करणीयः यतोहि समयः अल्पीयान् वर्तते इति कृत्वा अत्रैव विरामः करणीयः भवद्भ्यः सर्वेभ्यः नमः तत्र जयतु संस्कृतं जयतु भारतम्।